पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। श्री गुरुभ्यो नमः। निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेहराममद्वयम् सह प्रपञ्चकल्पितं ह्यनामरूपवास्तवं निराकृतिं निरामयं भजेहराममद्वयम् कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवचनाचैव जग्राहैन्द्रं शरासनम् खड्गं च परमप्रीतः तूर्णीचाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वदायासुररक्षसां स तेषां प्रतिशुश्राव राक्षसानां तदा वने प्रतिज्ञातश्च रामेण वधः संयतिरक्षसां ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्याद् उद्युक्तान् सर्वराक्षसान् करं त्रिशिरसं चैव दूषणं चैव राक्षसं निजगानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां राक्षसां निहतान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवदं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास मारीचन्नाम राक्षसं वार्यमणः सुबहुशः मारीचेन स रावणः। धन्यवादः। महान् सन्तोषः। उत्तमम्। अहम् इदानीं शेर् करोमि। श्लोकानाम् अन्वयक्रमः तस्मिन् विषये वयं पठन्तः स्मः। एकः श्लोकः अस्ति चेत् कथं वयं पठामः? श्लोकः तु पद्यरूपेण अस्ति, अत्र छन्दः अस्ति, छन्दकारणात् पदानि यत्र कुत्रापि भवन्ति। एक वाक्यरीत्या अत्र पदानां विन्यासः न भवति। अतः अस्माभिः किं करणीयम्? अर्थ अवगमनार्थम् यदा सामान्यवाक्येषु पदानि भवन्ति तथा तस्य रीअरेञ्ज् करणीयम्। तद् वयं तादृशं कुर्मः चेदेव अर्थ अवगमनं भवति। कविः अत्र श्लोके किं वक्तुम् इच्छति इति ज्ञातव्यं चेत् अत्र पदानाम् अर्थज्ञानं निश्चयेन अपेक्षितमेव। तद् अस्ति इति वयं चिन्तयामः। नो चेत् वयं एतद् डिक्षनरी कोशं दृष्ट्वा वयम् अवगन्तुमपि शक्नुमः। अनन्तरं तद् पर्याप्तं वा, तद् अर्थं बोधयति वा इति न बोधयति। केवलम् एकैकपदस्य अर्थं जानीमः,
किन्तु यदा तद् क्रमेण वाक्यरीत्या वयं स्थापयामः तदनन्तरमेव अत्र तात्पर्यं मिलति। अतः तद् कथं कर्तुं शक्नुमः? बहवः पद्धतयः सन्ति। अत्र बहु प्रसिद्धः ईदृशपद्धतिः, तस्य नाम अस्ति आकाङ्क्षापद्धतिः इति। अन्यरीत्यापि केचन कुर्वन्ति। किं कुर्वन्ति इत्युक्ते अत्र प्रथमाविभक्तिमध्ये सन्ति तद् पृथक् करोतु, द्वितीया पृथक् करोतु, तृतीया पृथक् करोतु, अनन्तरं निश्चयेन क्रिया भवति एव। कारणं वाक्यम् इत्युक्ते तत्र क्रिया सूचना आवश्यकं। तत्र क्रिया सामान्यतया एतद् तिङन्तम् इति उक्तमस्ति। वाक्यम् इत्युक्ते न्यूनातिन्यूनम् एक तिङन्तम् आवश्यकमेव। कदाचित् तिङन्तस्य स्थाने कृदन्त भवति। तद् अस्ति चेदपि वयं बालकः पठितः इति वदामः चेत् अत्र पठनक्रिया सूचना अस्ति एव। किन्तु पठितः तु कृदन्तम् इति वयं जानीमः, साक्षात् क्रियापदं नास्ति। बालकः अपठत् इत्युक्ते तत्र एक क्रियापदमस्ति। भवतु, ईदृश एक रीअरेञ्ज्मेण्ट्, पदानाम् एक रीअरेञ्ज्मेण्ट्, नूतनक्रमेण स्थापनं। किमर्थं स्थापनम् इत्युक्ते अर्थ अवगमनार्थं। तद् वयं कुर्मः चेत् किमपि एकः श्लोकः अस्ति चेत् तस्य अर्थं वयम् अवगन्तुं शक्नुमः। अनन्तरम् अत्र अन्य विषयाः अपि सन्ति। श्लोकेषु सन्धिः नित्या, सन्धि करणीयम् इति अस्ति एव। अतः सन्धिविच्छेदः करणीयः, सन्धिविच्छेदः करणीयः। अनन्तरं तत्र विद्यमान अन्य तद्धितान्तपदं वा अथवा कृदन्तपदं वा अथवा समस्तपदं वा एते के इति अस्माभिः ज्ञातव्यं। पुनः तद् समस्तपदमस्ति चेत् तस्य विग्रहवाक्यं, अनन्तरं तस्य कस्मिन् गणे भवति, द्वन्द्वः अथवा बहुव्रीहि वा अथवा अन्य तत्पुरुषः वा किमपि भवतु, कस्मिन् गणे भवति, एतत् सर्वं ज्ञानम् अपेक्षितं। तदा एव कविः यत् वक्तुम् इच्छति तद् वयं पूर्णतया आस्वादनं कर्तुं शक्नुमः। पुनः तत्र विद्यमान अलङ्कारः शोभते किल, अतः अलङ्कारविषये अपि किञ्चित् ज्ञानम् अपेक्षितम्। अनन्तरं छन्दः अस्ति चेत् कस्मिन् छन्दे श्लोकः रचितः, एतत् सर्वं वयं किञ्चित् पठितवन्तः इति कारणात् इदानीम् अस्माकं परिचयः अस्ति। अत्र अस्मिन् गोविदापाठे रघुवंशतः द्वितीयसर्गात् श्लोकाः, चित्ताः श्लोकाः सन्ति। पूर्णतया नास्ति, कालः नास्ति इति कारणात् चित्तश्लोकान् वयं पठामः। गतवर्गे वयं प्रथमश्लोकं पठितवन्तः, तद् प्रथमपाठे अस्ति। अद्य वयं द्वितीयश्लोकं स्वीकुर्मः। सर्वे कृपया पुस्तकमपि उद्घाटयन्तु। अत्र आङ्ग्लपुस्तके पुटसङ्ख्या 35, 35, श्लोकेषु अन्वयक्रमः, द्वितीयपाठः, अनन्तरं श्लोकेषु अन्वयक्रमः इति शीर्षके। श्लोकेषु अन्वयक्रमः एकपद्धत्या, आकाङ्क्षापद्धत्या वयम् अन्वयं कुर्मः। तस्याः कुरन्यास पवित्रपांसुम् अपांसुलानां दुरिकीर्तनीया, मार्गं मनुष्येश्वर धर्मपत्नी श्रुतेरिवार्तं स्मृतिरन्वगच्छत्। श्लोकः, तस्याः कुरन्यास पवित्रपांसुम् अपांसुलानां दुरिकीर्तनीया, मार्गं मनुष्येश्वर धर्मपत्नी श्रुतेरिवार्तं स्मृतिरन्वगच्छत्। श्लोकः, प्रथमम् अस्माभिः किं करणीयं? पदविभागः करणीयः। तदनन्तरं वयं प्रतिपदार्थं प्रति गच्छामः। प्रथमं तस्य विच्छेदः, सन्धिविच्छेदः करणीयः। अत्र दत्तमस्ति, पुस्तके अपि दत्तमस्ति। अतः भवन्तः पुस्तके यत् दत्तं तद् समानम् अत्र मया उट्टङ्कितं, तावदेव। तस्याः
पुरन्यास पवित्रपांसुम् अपांसुलानां तुरि कीर्तनीया मार्गं मनुष्येश्वर धर्मपत्नी श्रुतेः इव अत्तं स्मृतिः अनु अगच्छत् अन्वगच्छत्। अत्र भवन्तः पश्यन्ति चेत् पाठलवर्णेन अक्षराणि सन्ति, पदानि अपि। तद् समस्तपदं समस्तपदम् इति सूचयितुं पाटलवर्णस्य प्रयोगः कृतः। अनन्तरं मध्ये एक सेपरेशन् अपि कृतम् अस्ति, कुर अनन्तरं डाश् न्यास डाश्। तद् किं सूचयति, अत्र चत्वारि पदानि सन्ति समस्तपदे इति दर्शयितुं। पुनः अनन्तरम् अत्र मनुष्य ईश्वर अस्माकं सौकर्यार्थं कृतम् अस्ति। तद्विना अपि वयम् अवगन्तुं शक्नुमः एव। अस्तु, इदानीं सन्धिविच्छेदः कृतः। ईदृशं सन्धिविच्छेदः करणीयः। कुत्रचित् सन्धि भवति, कुत्रचित् केवलं गुणिताक्षरं भवति। अत्र तद् विभजनं कृतमस्ति। उदाहरणार्थं पांसुम् अपांसुलानां, पांसुम् अनन्तरम् अपांसुलानाम्। अत्र सन्धिविषये अपि किञ्चित् पश्यामः, कुत्र कुत्र सन्धि अस्ति इति। कुरन्यास पवित्र पांसुम्, अत्र सन्धि नास्ति। समस्तपदं पांसुम् अपांसुलानां परे एक स्वर अक्षरम् अस्ति इति कारणात् अत्र केवलं गुणिताक्षरं भवति, इम् अ मा भवति, तावदेव। अत्र सन्धिः नास्ति। अनन्तरम् अत्र सन्धिः अस्ति, पांसुलानां, तत्र अनुस्वार सन्धिः अस्ति। अनन्तरं मार्गं, तत्रापि अनुस्वार सन्धिः सर्वदा भवति। कारणं मकारात् परे स्वरः अस्ति चेत् मकारः तिष्ठति, अनन्तरं गुणिताक्षरं भवति। मकारात् परे किमपि व्यञ्जनं भवति चेत् तद् मकारः अनुस्वारः भवति इति वयं जानीमः। तदेव अनुस्वारसन्धिः। अनुस्वारसन्धिः सामान्यतया सर्वत्र भवति एव, अधिकतया भवति, सर्वत्र इति न, अधिकतया भवति। अनन्तरम् अत्र पश्यामः चेत् मनुष्येश्वर धर्मपत्नी, यद्यपि एक समस्तपदम्, अत्र यदा मेलनं भवति एकैकप्रातिपदिकं स्वीकृत्य अनन्तरं वयं मेलयामः किल, तद् न समासे सन्धि करणीयः एव। अत्र मनुष्य ईश्वर, अत्र मनुष्येश्वर, अत्र एक गुणसन्धि आ इ ए ओ अभवत्, एक गुणसन्धि अस्ति। अनन्तरं श्रुतेः इव, अत्र विसर्गसन्धिः। विसर्गस्य स्थाने रेपः आदेशः, कारणं विसर्गात् पूर्वम् एकारः अस्ति इति कारणात् रेपः। अत्र श्रुतेरिवार्तम्, अत्र एक विसर्गसन्धि रेप आदेशः। अनन्तरं इव अर्थम्, इवार्थम्, अत्र एक सवर्णदीर्घसन्धिः अस्ति, इवार्थम्। अनन्तरं स्मृतिः अन्वगच्छत्, स्मृतिः, पुनः अत्र विसर्गसन्धि रेपादेशः, कारणं विसर्गात् पूर्वम् इकारः अस्ति इति कारणात् रेपादेशः। अनन्तरं अन्वगच्छत्, अन्वगच्छत् अनु अगच्छत्, अत्र एण् सन्धि, उकारस्थाने वकार आदेशः, एण् सन्धि, अनु अगच्छत् अन्वगच्छत्। अनन्तरम् अन्ये एक किमपि मया त्यक्तम्, अहं न जाने, अन्य एक सन्धि अस्ति, तस्याकुरन्यास। यद्यपि अत्र विसर्गः अस्ति, किन्तु तद् जिह्वामूलीयः, कारणं परे ख अस्ति, ख अस्ति इति कारणात् जिह्वामूल्ये तस्य तस्याकुरन्यास इति भवति। लेखनसमये विसर्ग एव, किन्तु तस्य उच्चारणं जिह्वामूलीय उच्चारणम् इति सन्देहः सन्ति। अत्र किमपि सन्देहः अस्ति वा? अस्तु, महोदय। उत्तमम्। इदानीम् एकः अवकाशः,
अस्माभिः सन्धिः पठितविषयः एव इति इदानीं वयं पुनस्मानरीत्या पश्यामः। तस्य आवश्यकता अस्ति। श्लोक अन्वयः भवति चेत् तत्र सन्धिज्ञानम् आवश्यकमेव। अनन्तरं वयं किं कुर्मः, किञ्चित् अर्थम् अवगच्छामः। तदा एव प्रतिपदार्थात् पूर्वं कविः किं सूचयितुम् इच्छति इति एकवारं वदामि। सन्दर्भः कः इति वयं यः दृष्टवन्तः, अत्र दिलीपः अनन्तरं सुदक्षिणा द्वयोः अपत्यं नास्ति इति कारणात् अत्र अपत्यार्थम् अत्र गुरोः वशिष्ठस्य आश्रमम् आगतवन्तौ। अत्र गुरुः उक्तवान्, कामधेनोः पुत्री अत्र नन्दिनी मम आश्रमे अस्ति, तस्याः सेवां कुरुतौ इति। अतः सेवां कुरुतः। प्रथमश्लोके एतत् वयं दृष्टवन्तः। मालया पूजां कृत्वा सर्वं कृत्वा इदानीं वनाय मोचितः अथवा मोचिता, नन्दिनी मोचिता। इदानीम् अग्रे नयति कालिदासः। द्वितीयश्लोकः, द्वितीयसर्गे द्वितीयश्लोकः। तस्याः कुरन्यास पवित्रपांसुम् अपांसुलानां दुरीकीर्तनीया मार्गं मनुष्येश्वर धर्मपत्नी श्रुतेरिव अर्थं स्मृतिः अन्वगच्छत्। इदानीं सा विमोचिता अस्ति नन्दिनी। नन्दिनी गच्छति, कुत्र गच्छति? वनं प्रति गच्छति, चरणार्थं वनं प्रति गच्छति। तदा मनुष्येश्वर धर्मपत्नी, मनुष्येश्वर धर्मपत्नी का? सुदक्षिणा। सुदक्षिणा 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 तस्याः तस्याः नन्दिन्याः मार्गम् अन्वगच्छत्। मनुष्येश्वर धर्मपत्नी तस्याः नन्दिन्याः धेनोः मार्गम् अन्वगच्छत्, अनुसरति। यथा सा गच्छति धेनुः, तथा सा अपि अत्र सुदक्षिणा अपि पत्नी अपि अनुगतवती इति एकः मुख्यविषयः तदेव। तदनन्तरं ये सर्वं वदति। मनुष्येश्वर धर्मपत्नी अत्र पश्यतु, कालिदासः अस्मिन् श्लोके पत्नी इति पदप्रयोगं कृतवान्। पूर्वस्मिन् श्लोके जाया इति पदप्रयोगः, अत्र धर्मपत्नी इति उक्तवान्। धर्मपत्नी इत्युक्ते पतिः धर्मम् आचरति, तन्निमित्तं साहाय्यं करोति, तस्य साहाय्यं करोति इति धर्मपत्नी। इदानीं दिलीपः राजा सेवां करोति, कारणं किम्? एक धर्म आचरणम् ईदृशं करोतु इति गुरुः उक्तवान्, गुरोः वाक्यपरिपालनं करोति। अनन्तरं यद्यपि सः साम्राट् एक सामान्य एक धेनोः रक्षणं करोति, सेवां करोति, एतद् धर्मार्थं, कारणं गुरुः उक्तवान्। एतद् पुत्रभाग्यमपि एक धर्मविषयः, अग्रे नेतव्यं किल, तस्य कुलवर्धनं भवतु। अतः अनन्तरं सः तु राजा, पुत्रः नास्ति चेत् अनन्तरं राज्यपरिपालनं सर्वम् अस्ति। अतः सः धर्मार्थम् इदानीम् एक कार्यं करोति, अतः धर्मपत्नी अपि तस्य सहायं करोति। अतः धर्मपत्नी इति पदप्रयोगः। सा कीदृशी? सा कीर्तनीया, सा सामान्या न, सा कीर्तनीया इति अत्र बहु कीर्तिः अस्ति, श्लाघनीया इति अर्थे। कुत्र? दुरी अग्रे। केषां दुरी अग्रे? अपांसुलानां दुरी। अपांसुला, पांसुला अपांसुला, नञ् समासः। अपांसुला इति, पांसुला इत्युक्ते किं? पांसु इत्युक्ते दोषः इति अर्थे, धूलि
पांसु सामान्यतः धूलि धूलि इति पोल्यूशन् दोष पांसुला इत्युक्ते स्वैरिणी इति अर्थे भवति महिला कथञ्चित् तस्याः इच्छानुसारं यत् सर्वं करोति उत्तमा नास्ति इति अर्थे भवति दोषयुक्ता इति अर्थे भवति अपांसुला इत्युक्ते पवित्रा पतिव्रता बहुशुद्धा तादृशम् अपांसुला अपांसुलानां मध्ये कीर्तनीया दुरीकीर्तनीया अग्रे यदा अपांसुलानाम् एक गणः भवति चेत् तत्र सुदक्षिणा दुरी अग्रे अस्ति तादृशी सुदक्षिणा अन्वगच्छत् तस्य अन्वगच्छत् तस्याः मार्गम् अन्वगच्छत् कस्याः मार्गं नन्दिन्याः मार्गम् अन्वगच्छत् धेनोः मार्गम् अन्वगच्छत् अनन्तरम् इदानीं मार्गविषये वदति मार्गः इदानीं कीदृशः पुरन्यास पवित्रपांसुं मार्गम् अन्वगच्छत् नन्दिनी सामान्या न कामधेनोः पुत्री अतः तस्याः वैशिष्ट्यमस्ति सा यदा मार्गे गच्छति तस्याः कुराः अत्र पतन्ति एव मार्गे यदा चलनं भवति चेत् मार्गस्य उपरि तस्य कुरन्यासः भवति स्थापितं भवति तेन कारणेन तत्र मार्गे विद्यमानपांसवः पवित्राः भवन्ति तस्याः पादस्पर्शनेन कुरस्पर्शनेन मार्गे विद्यमान धूलिः इदानीं पांसु धूलि समानमेव पवित्र पांसुः पवित्रः भवति धूलि इत्युक्ते वदामः चेत् पवित्र धूलि स्त्रीलिङ्गे भवति समानार्थे अनन्तरं पांसु समानार्थकः डस्ट् पांसु पुल्लिङ्गपदं मार्गे पुल्लिङ्गपदम् इति कारणात् कालिदासः अत्र पांसु पुल्लिङ्गपदमपि उपयोगं कृतवान् अस्ति अतः इदानीं मार्गः पवित्रः जातः अतः कुरन्यास पवित्रपांसुं मार्गं पवित्रपांसवः सन्ति तादृश मार्गम् एषा अनुसरति का अनुसरति अपांसुलानां दुरीकीर्तनीया मनुष्येश्वर धर्मपत्नी सुदक्षिणा अनुसरति कालिदासः किल अत्र उपमा विना कथम् अतः एक उपमालङ्कारः अत्र अस्ति श्रुतेः इव अर्थम् इति एक दृष्टान्तः अत्र अस्ति स्मृतिः अस्ति श्रुतेः एव अर्थं स्मृतिः इति अन्वगच्छति इति स्मृतिः मनुस्मृतिः बहवः स्मृतयः सन्ति श्रुतिः इत्युक्ते वेदः वेदे उक्तम् अर्थम् अनुसृत्य स्मृतिवाक्यानि भवन्ति स्मृतिः बोधयति यथा वेदे उक्तं तथा अत्र स्मृतिः अपि बोधयति इति अर्थं बोधयति अन्वगच्छति इति तदा अनुसृत्य वाक्यं रचयति तथा धेनुः नन्दिनी यथा गच्छति अतः यस्मिन् मार्गे गच्छति तद् मार्गम् अनुसरति का सुदक्षिणा स्वयं किमपि एक मार्गं स्वीकरोति वा न यत्र अथवा येन मार्गेण धेनुः गच्छति तस्य अनुसरणं करोति सुदक्षिणा यथा स्मृतिः अत्र वेदस्य अर्थ अनुसरणं करोति तथा इति एक उपमा अलङ्कारः अपि अत्र अस्ति सामान्य अर्थः अतः तस्याः नन्दिन्याः कुर इत्युक्ते फूड्
पशुः भवति चेत् तत्र हूड् भवति किल। कुरन्यास तत्र स्थापनेन कुरन्यास पवित्र पांसुः इदानीं पवित्रः जातः। अनन्तरम् अपांसुलानां दुरी पांसुलानाम् अपांसुलानां पतिव्रतानां समूहे दुरीकीर्तनीया अग्रे सा पुरतः अस्ति, तेषाम् अग्रे अस्ति तादृशी राज्ञी मनुष्येश्वर धर्मपत्नी तादृशी सुदक्षिणा मार्गम् अन्वगच्छत् अनुसरति। तस्याः नन्दिन्याः यथा स्मृतिः श्रुतेः अर्थम् अनुसरति तथा इति अर्थः। अनन्तरम् अन्वयः अपांसुलानां दुरीकीर्तनीय एतद् कथं वाक्यरीत्या वयम् आनीतवन्तः तद् आकाङ्क्षापद्धत्या वयम् आनयामः। अत्र पुस्तके लिखितमस्ति इति कारणात् तदपि वयं पठामः। एतद् कथं भवति चेत् तन्निमित्तमेव आकाङ्क्षापद्धतिः अथवा रचनापद्धतिः। अस्तु, अपांसुलानां दुरीकीर्तनीया मनुष्येश्वर धर्मपत्नी तस्याः कुरन्यास पवित्रपांसुं मार्गं श्रुतेः अर्थं स्मृतिः इव अन्वगच्छत्। अस्तु, इदानीं वयं किं कुर्मः, प्रतिपदार्थं वयं दृष्टवन्तः एव, अहम् उक्तवान्। अनन्तरं पुस्तके अपि दत्तमस्ति, भवन्तः पठितुं शक्नुवन्ति, आङ्ग्लभाषायामपि तत् दत्तमस्ति। अनन्तरं तात्पर्यं यत् मया उक्तं तदपि पुस्तके अस्ति, अहं पठामि, केवलं भवन्तः शृण्वन्तु। दिलीपस्य पत्नी सुदक्षिणा न साधारणी, सा पतिव्रतानां पुरतः गणनीया। नन्दिन्याः कुरैः पवित्रा धूलिः यस्मिन् मार्गे आसीत् तमेव मार्गम् अनुसृत्य गतवती सा। यथा वेदैः उक्तम् एव अर्थं स्मृतयः अनुसृत्य कथयन्ति तथा इति दृष्टान्तः। चक्रवर्तिनः पत्नी अपि गोमार्गे गतवती। पति दिलीपः यत् कार्यं करोति श्रद्धया स्वयमपि तत् करोति स्म सा इत्यतः धर्मपत्नी इति तस्याः विशेषणम्। अस्तु, इदानीं वयं किं कुर्मः, अत्र अन्वयक्रमं प्रति गच्छामः। अतः किं करणीयम्, अत्र कुत्र अस्ति क्रियापदम् इति अन्वेषणं करणीयम्। अन्वगच्छत्, अनु एक उपसर्गः, अनु अगच्छत् अन्वगच्छत्, एतद् लङ् भूतकालार्थे। अनन्तरम् अन्वगच्छत्। इदानीं प्रश्नं पृच्छामः, का अन्वगच्छत्? मनुष्येश्वर धर्मपत्नी अन्वगच्छत्। कीदृशी मनुष्येश्वर धर्मपत्नी? कीर्तनीया मनुष्येश्वर धर्मपत्नी अन्वगच्छत्। कुत्र कीर्तनीया? दुरीकीर्तनीया। दुरीकीर्तनीया मनुष्येश्वर धर्मपत्नी अन्वगच्छत्। कासां दुरी? अपांसुलानां दुरी। अपांसुलानां दुरीकीर्तनीया मनुष्येश्वर धर्मपत्नी अन्वगच्छत्। कम् अन्वगच्छत्? मार्गम् अन्वगच्छत्। अनन्तरं कीदृशं मार्गम् अन्वगच्छत्? कुरन्यास पवित्रं मार्गम् अन्वगच्छत्। कस्याः मार्गं? तस्याः मार्गम् अन्वगच्छत्। सा नन्दिनी एकमार्गे गच्छति, अनन्तरं सुदक्षिणा अन्यमार्गे गच्छति इति न, तस्याः नन्दिन्याः मार्गम् अन्वगच्छत्। अनन्तरं कथम् अन्वगच्छत्? श्रुतेः अर्थं यथा स्मृतिः अन्वगच्छत् तथा सुदक्षिणा
नन्दिन्याः मार्गम् अन्वगच्छत्। इदानीम् एतत् स्पष्टं भवति। ईदृशं वयं प्रश्नं पृष्ट्वा एतत् सर्वं यदा इदानीं वयं दृष्टवन्तः पुस्तके दत्तमस्ति, पुनः पुनः पठन्तु। तद् पुनः पुनः ईदृशमेव योजयित्वा एकैकपदं योजयित्वा वयं वदामः चेत् अन्ते सामान्यतया एक अन्वयः मिलति एव। अतः अन्वयः इत्युक्ते वाक्यरीत्या अत्र पदानि पतन्ति। अस्तु, तदनन्तरम् अत्र किं भवति इत्युक्ते एक विश्लेषण, पदविश्लेषण। अत्र तदपि एक पद्धतिः, अपेक्षितपद्धतिः। अतः पदविवरणं विषये वयं पश्यामः। अत्र प्रथमपदं किं? तस्याः। तस्याः विषये इदानीं वक्तव्यं। तद् शब्दः दकारान्तः, दकारान्तः स्त्रीलिङ्गः। तद् शब्दः षष्ठी एकवचनं। पूर्ण एक अभिवादः एव, सर्वविवरणं मिलति। अतः एक पदं भवति चेत्, नामपदं भवति चेत् तस्य अन्तः वक्तव्यः, प्रातिपदिकस्य अन्तः, पदस्य न प्रातिपदिकस्य। तदनन्तरं लिङ्गः, तदनन्तरं विभक्ति वचनम्। अनन्तरम् अग्रिमपदं किं? कुरन्यास पवित्रपांसुं, समस्तपदम्। एवं तस्य विश्लेषणं किं? कुरन्य उकारान्तः पुल्लिङ्गः कुरन्यास पवित्रपांसु शब्दः। अनन्तरं द्वितीयविभक्ति एकवचनं, पुल्लिङ्गशब्दः, पांसु पुल्लिङ्गशब्दः। अत्र पुनः एतद् समस्तपदं बहुव्रीहि इति कारणात् मार्गं प्रति गच्छति। अस्तु, तद् यदा वयं समासविषये पठामः अथवा समासविषये पश्यामः तदा स्पष्टं भवति। अनन्तरम् अग्रिमपदं दुरि। दुरि दुर् शब्दः, प्रातिपदिकं दुर्। अतः रेपान्तः दुर् शब्दः स्त्रीलिङ्गः। सप्तमी एकवचनं, दुर् शब्दस्य दुरि सप्तमी एकवचनम्। अनन्तरं कीर्तनीया आकारान्तः स्त्रीलिङ्गः कीर्तनीया शब्दः प्रथमविभक्ति एकवचनं। कीर्तनीया पदं कृदन्तपदं। कथं? अनीयत्, पठनीयं, पठनीयः, कीर्तनीया, कीर्तनीयः। स्त्रीलिङ्गे इति कथं टाप् योजितम्। एतद् अनीयत्, कीर्ति धातु अनन्तरम् अनीयर् प्रत्यय योजयित्वा कृदन्तपदं प्राप्तं, कीर्तनीया। अनन्तरं मार्गम् इति पदमस्ति। अतः अकारान्तः पुल्लिङ्गः मार्गशब्दः द्वितीयविभक्ति एकवचनम्। अनन्तरं मनुष्येश्वर धर्मपत्नी ईकारान्तः स्त्रीलिङ्गः मनुष्येश्वर धर्मपत्नी शब्दः प्रथमविभक्ति एकवचनम्। अनन्तरं श्रुतेः इति पदमस्ति। श्रुतिः इकारान्तः स्त्रीलिङ्गः श्रुतिशब्दः षष्ठी एकवचनम्। श्रुति पुनः श्रुति एक कृदन्तपदं। श्रु धातोः परे इत्तिन् इति एकः प्रत्ययः, कृत् प्रत्ययः योजयामः चेत् श्रुतिः, श्रुति इति मिलति। अनन्तरं सुप् योजयित्वा श्रुतिः, एतत् कृदन्तपदं। श्रु धातुः इत्तिन् प्रत्ययः।
स्त्री प्रत्ययः इक्तिन् प्रत्ययः। अतः यदा यत्र कुत्रापि इक्तिन् प्रत्ययं योजयामः चेत् यत् मिलति तद् स्त्रीलिङ्गे भवति तत् पदम्। इव अव्ययम्, अत्तम्, अकारान्तः पुल्लिङ्गः अर्थशब्दः, द्वितीया विभक्ति एकवचनम्। अनन्तरं स्मृतिः, स्मृतिः समानमेव, स्मृ धातोः परे इक्तिन् प्रत्ययः योजयित्वा स्मृति इति पदं मिलति। इकारान्तः स्त्रीलिङ्गः स्मृतिशब्दः प्रथम एकवचनम्। अनन्तरम् अन्वगच्छत्, अनुपूर्वकः गम् धातोः लङ् प्रथम पुरुष एकवचनम्। अनुपूर्वकः उपसर्गपूर्वकः लङ् प्रथम पुरुष एकवचनम्। इदानीं वयं पदविश्लेषणं कृतवन्तः, पासिङ्ग् तद् अभवत्। अनन्तरं समासविषये द्रष्टव्यः। समासं पश्यामः चेत् अत्र पर्पल् पाठलवर्णे मुद्रितमस्ति, कुरन्यास पवित्रपांसुं पदम्। अत्र कुराणां न्यासः कुरन्यासः षष्ठी, कुराणां न्यासः वदतु अथवा कुरस्य न्यासः वदतु, कुरन्यासः मिलति। किन्तु एककुर न भवति, चत्वारः कुराः भवन्ति किल पशोः। अतः कुराणां न्यासः, न्यासः तत् स्थापनं, कुराणां न्यासः कुरन्यासः षष्ठी तत्पुरुषः। अनन्तरं कुरन्यासैः पवित्राः, कुरन्यासपवित्राः अथवा कुरन्यासेन पवित्राः अथवा कुरन्यासेन पवित्रः किमपि वदतु, कुरन्यासपवित्रः इति मिलति। अत्र बहुवचने उक्तम् अस्ति, कारणं चत्वारः कुराः सन्ति, अनन्तरं दूलयः अपि बह्व्यः सन्ति इति कारणात् अत्र बहुवचनमेव उचितम्। अतः कुरन्यासपवित्राः। अनन्तरं कुरन्यासपवित्राः पांसवः, पांसु तत्र बहुवचनं पांसवः। कर्मधारयः कुरन्यासपवित्राः, अनन्तरं ते पांसवः च इति वक्तुं शक्नुमः, अथवा एतत् पर्याप्तमपि। कुरन्यासपवित्राः पांसवः, एतत् कर्मधारयः। कुरन्यासपवित्राः पांसवः यस्य सः, कुरन्यासपवित्रपांसुः। अत्र यस्य सः पुल्लिङ्गं, कारणं किम्? एतद् मार्गस्य विशेषणं। किमपि बहुव्रीहिः भवति चेत् सामान्यतया बहुव्रीहिः एक अड्जेक्टिव् भवति, अन्यपदस्य विशेषणं भवति। अतः एतत् कस्य विशेषणं? मार्गस्य विशेषणं। मार्गे पांसवः सन्ति, ते कीदृशाः इत्युक्ते पवित्राः। कथं पांसवः एतद् पवित्राः भवन्ति इति कारणात् अत्र कारणमपि उक्तमस्ति। कारणं नन्दिन्याः पुरस्पर्शनेन पवित्राः जाताः। अतः इदानीं कुरन्यासपवित्रपांसवः यस्य सः मार्गः इति अर्थे। अतः पुल्लिङ्गपदं कुरन्यासपवित्रपांसुः वयं प्राप्तवन्तः। किन्तु पदं किम् अस्ति? पांसुम् इति अस्ति। अतः किं करणीयं? द्वितीया विभक्ति एकवचन सुप् दर्शनीयः, तम् इति दर्शयामः। अतः कुरन्यासपवित्रपांसुम्
अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् पृच्छतु। अनन्तरम् अपांसुलानाम् इति अन्य एक समासपदमस्ति, तद् बहु सुलभं। न पांसुलानाम्, अपांसुलानां, नै तत्पुरुषः, नै तत्पुरुषः। अनन्तरं मनुष्येश्वर धर्मपत्नी, बहु सुलभमेव। मनुष्याणाम् ईश्वरः मनुष्येश्वरः, षष्ठी तत्पुरुषः। अनन्तरं धर्मस्य पत्नी, धर्मपत्नी षष्ठी तत्पुरुषः, किन्तु अर्थः धर्मस्य पत्नी न धर्माय पत्नी। अत्र चतुर्थी एव उचितं। चतुर्थी अर्थे एव अत्र प्रयोगः अपि। धर्माय पत्नी अथवा धर्मार्थं पत्नी। पतिः धर्मकार्यं करोति, तस्य सहायार्थं पत्नी इति अर्थे। धर्मार्थं च, धर्मार्थमपि चतुर्थी एव सूचयति, धर्माय अपि चतुर्थी एव सूचयति। किन्तु किमर्थम् अत्र विग्रहवाक्ये वयं धर्मस्य पत्नी इति लिखामः? कारणं चतुर्थी अर्थे पाणिनि एतत् समस्तपदे पाणिनिसूत्रं नास्ति। अतः सूत्र अभावात् वयं धर्माय पत्नी इति लेखितुं न शक्नुमः। पाणिनि पद्धत्या दोषाय भवति। अतः धर्मस्य पत्नी इति वयं विग्रहवाक्ये लिखामः, षष्ठी तत्पुरुषः इति। किन्तु अर्थः कः इत्युक्ते सा धर्मस्य पत्नी न, सा धर्मार्थं पत्नी। अस्तु, मनुष्येश्वर धर्मपत्नी षष्ठी तत्पुरुषः। एतत् सर्वं बहु सूक्ष्मविषयः, अस्माकं स्तरे न अपेक्षितः। किन्तु वयं धर्मस्य पत्नी इति वदामः चेत्, यद्यपि अत्र लिखितमस्ति धर्मस्य पत्नी, किन्तु किं ध्वन्यते इत्युक्ते धर्मार्थं पत्नी इति एव अर्थः ध्वन्यते। अनन्तरं मनुष्यस्य धर्मपत्नी, मनुष्येश्वरः, मनुष्याणाम् ईश्वरः षष्ठी तत्पुरुषः, पुनः धर्मपत्नी षष्ठी तत्पुरुषः, पुनः मनुष्येश्वरस्य धर्मपत्नी, मनुष्येश्वर धर्मपत्नी, सर्वं षष्ठी तत्पुरुषः एव। बहु सुलभः समासः। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् पृच्छतु। अनन्तरम् अत्र श्लोके पश्यामः चेत् उपमा अलङ्कारः अस्ति एव। उपमा अलङ्कारः श्रुतेः वार्तं स्मृतिः अन्वगच्छत्। अत्र उपमानद्वयम् अस्ति, उपमेयद्वयम् अस्ति। इदानीं धेनुः नन्दिनी, नन्दिनी गच्छति, अनन्तरं सुदक्षिणा अनुगच्छति। यथा वेदः अस्ति, श्रुतिः अस्ति, श्रुतेः अर्थं स्मृतिः अनुगच्छति। इदानीं स्मृतिः उपमानम्, उपमेयं सुदक्षिणा। अनन्तरम् अत्र पुनः उपमेयं नन्दिन्याः मार्गः, तस्याः मार्गः, तद् उपमेयम्। अत्र उपमानं श्रुतेः अर्थः। अनन्तरम् अत्र साधारणधर्मः कः? साधारणधर्मः अनुगमनम्, अन्वगच्छत्, साधारणधर्मः तत्रापि अन्वगच्छति। अनन्तरम् अत्र स्मृतिः अपि श्रुतेः अर्थम् अन्वगच्छत्। अनन्तरम् इव इति एक उपमावाचकमपि अस्ति, इति कारणात् पूर्णोपमा। अनन्तरम् अन्य एकः अलङ्कारः अपि अत्र अस्ति। इदानीम् अपांसुलानाम् इति अस्ति, अनन्तरं पांसु अपि अस्ति। कुरन्यास पवित्र पांसुम अपांसुलानां, का अपांसुला, अनन्तरं पांसु। पांसु इत्युक्ते पोल्यूटेड्, दोषः। अपांसु इति दोषरहितः।
अरे एका महिला दोषरहिता कथम् एक दोषयुक्तमार्गेण गन्तुं शक्नोति इति भाति। वास्तविकरीत्या तादृशमस्ति वा? पांसु यद्यपि पांसवः सन्ति मार्गे, इदानीं ते पवित्राः, इदानीं ते दोषयुक्ताः न, ते पोल्यूटेड् न, पवित्राः। तद् यदा वयं पूर्णतया श्लोकं पठामः तदा एव वयम् अवगन्तुं शक्नुमः। अतः भासते इति कारणात्, विरोधः भासते इति कारणात् विरोधाभासः, विरोधाभास अलङ्कारः अस्ति। कारणम् एका अपांसु महिला पांसु मार्गे गच्छति इति असामान्यतया अर्थः भवति, किन्तु तादृशं नास्ति, केवलं आभासते इति कारणात् अत्र विरोधाभासः। अनन्तरम् अत्र चेकानुप्रासः अस्ति। कुरन्यास पवित्र पांसुम् अपांसुलानां पांसु पांसु एक चेकानुप्रासः अस्ति। अस्तु, अनन्तरम् अत्र वृत्तं पश्यामः चेत् उपजातिवृत्तम्, उपजातिवृत्तं कथं वयम् अवगच्छामः इत्युक्ते अत्र तस्याः, अत्र ता परे एक संयुक्ताक्षरम् अस्ति इति कारणात् आरम्भे किं भवति इत्युक्ते गुरु, गुरु इति कारणात् अत्र इन्द्रवज्र। अनन्तरं पुरन्यास पवित्र पांसुम् अपांसुलानाम्, अत्र अ अस्ति, परे पा अस्ति इति कारणात् आ एक लघु एव। अत्र यदि उपेन्द्रवज्र, द्वितीयपादः उपेन्द्रवज्र। अनन्तरं तृतीयपादः मार्गं मा, दीर्घ इति कारणात् गुरु, गुरु इति कारणात् तत्र इन्द्रवज्र। अनन्तरं श्रुतेः, श्रु, श्रु पुनः लघु, अतः एतद् उपेन्द्रवज्र, लघु इति कारणात् उपेन्द्रवज्र। अतः प्रथमः इन्द्रवज्र, अनन्तरं द्वितीयपि उपेन्द्रवज्र, अनन्तरं तृतीयपि इन्द्रवज्र, तृतीयपादः। प्रथमपादः इन्द्रवज्र, द्वितीयपादः उपेन्द्रवज्र, तृतीयपादः इन्द्रवज्र, चतुर्थपादः उपेन्द्रवज्र, मिश्रणं भवति इति कारणात् उपजातिवृत्तम्। अस्तु, अत्र किमपि सन्देहः अस्ति वा? सन्देहः नास्ति चेत् वयम् अग्रे गच्छामः, अग्रिमश्लोकं प्रति गच्छामः। सन्देहः अस्ति चेत् कृपया पृच्छतु। एतद् परीक्षामध्ये छन्दविषये न पृच्छन्ति, किन्तु अस्माकं ज्ञानार्थं तदपि वयं पठितवन्तः इति कारणात् अलङ्कारविषये, अनन्तरम् अत्र छन्दविषये अहं वदन् अस्मि। किन्तु परीक्षामध्ये आकाङ्क्षापद्धतिः पृच्छन्ति, अनन्तरं क्रमः सर्वं पृच्छति, अनन्तरं पदविभागं पृच्छन्ति, अनन्तरं समासविषये पृच्छन्ति, अनन्तरम् अन्वयः, अन्वयरचना पृच्छति, तात्पर्यं पृच्छति, सर्वं पृच्छति। अग्रिमः श्लोकः। आस्वादवद्भिः कवलैस्तृणानां कण्डूयनैर्दंश निवारणैश्च अव्याहतैस्वैरगतैः सतस्याः सम्राट् समाराधन तत्परोऽभूत्। आस्वादवद्भिः कवलैस्तृणानां कण्डूयनैर्दंश निवारणैश्च अव्याहतैस्वैरगतैः सह तस्या सम्राट् समाधान तत्परः अभूत्। श्लोकः तस्य सन्धिविच्छेदं कुर्मः। आस्वादवद्भिः कवलैः तृणानां कण्डूयनैः दंश निवारणैः च अव्याहतैः
स्वैरगतैः सः तस्याः सम्राट् समाराधन तत्परः अभूत्। पुस्तके अस्ति। अनन्तरम् इदानीम् अत्र सन्धिविषये पश्यामः। अत्र तृणानां कण्डूयने अत्र अनुस्वारसन्धिः अस्ति। कवलैः तृणानाम् अत्र विसर्गसन्धि। कवलैः विसर्ग परे सकारः अस्ति इति कारणात् अत्र सकारादेशः सत्वम्। अतः विसर्गस्थाने सकारः आदेशः कवलैस्तृणानाम् अभवत्। अनन्तरं कण्डूयनैः परे दंश अस्ति इति कारणात् अत्र विसर्गस्य स्थाने रेपादेशः। कारणं विसर्गस्य पूर्वम् ऐ अस्ति इति कारणात् रेपादेशः। कण्डूयनैर् दंश इति गच्छति। अनन्तरं दंश निवारणैः च अत्र एकः विसर्गः अस्ति। विसर्गस्य स्थाने सकारादेशः। अनन्तरं सकार परे चकारः अस्ति इति कारणात् अत्र शुत्वसन्धि अपि भवति। अतः शकारः आगतः। अनन्तरं अव्याहतैः स्वरैः पुनः अत्र विसर्गसन्धि। विसर्गस्य स्थाने पुनः सकारादेशः। कारणं परे इस् सकारः अस्ति इति कारणात् सकारादेशः। अनन्तरं स्वैरगतैः सह पुनः अत्र परे सकारः अस्ति इति कारणात् दन्त्य अस्ति इति कारणात् विसर्गस्य स्थाने सकारादेशः। अनन्तरं सः तस्याः अत्र सकार विसर्गस्य सकारात् परे अकारं विना अन्य किमपि अस्ति चेत् अत्र लोपः भवति। अतः अत्र लोपादेशः विसर्गस्य लोपः। सम्राट् समाराधन तत्परः अभूत्। अतः पुनः अत्र विसर्गसन्धिः। विसर्गस्य उत्वम् आदेशः। अनन्तरम् उत्वम् अस्ति इति कारणात् आ उ ओ जातः गुणसन्धि। अनन्तरं पुनः अत्र परे अकारः अस्ति इति कारणात् पूर्वरूपसन्धि। कति सन्देहसन्धि पश्यतु। अनन्तरम् अन्ये एकः विशेषः अत्र किम् इत्युक्ते यदा अन्य एकमपि अहं त्यक्तवान्। आस्वादवद्भिः कवलैः अत्र विसर्गः अस्ति। विसर्गात् परे एक क अस्ति। अतः इदानीं विसर्गः जिह्वामूलीयः भवति। सन्धि जिह्वा आस्वादवद्भिः कवलैः इति गच्छति। यद्यपि विसर्गः तद् उच्चारणे जिह्वामूलीयः। एक विसर्गसन्धिं पश्यामः चेत् कीदृश आदेशाः भवन्ति? विसर्गस्य लोपः भवति अथवा विसर्गस्य रेपादेशः भवति अथवा विसर्गस्य सकारादेशः भवति अथवा विसर्गस्य उत्वं भवति अथवा विसर्गस्य स्थाने जिह्वामूल्ये भवति। पञ्चविधाः भवन्ति। अत्र सर्वम् अस्ति। अत्र अस्मिन् श्लोके विशेषणं किम् इत्युक्ते कालिदासः विसर्गस्य आदेश सर्वम् अत्र तस्य प्रयोगः अत्र कृतः। आस्वादवद्भिः कवलैः तत्र जिह्वामूलीयः सन्धिः अस्ति। विसर्गसन्धिः जिह्वामूलीयः। अनन्तरं अत्र कवलैस्तृणानां सकारादेशः अस्ति। कवलैस्तृणानाम् अत्र सकारादेशः अस्ति। अनन्तरं रेपादेशः अपि वयं दृष्टवन्तः। कण्डूयनैः दंश अत्र एक रेपादेशः। अनन्तरम् अत्र सकारादेशः। बहुत्र वयं सकारादेशं दृष्टवन्तः।
अव्याहतैः स्वरः गतैः सह अनन्तरं सः तत्र लोपः विसर्गस्य लोपः अनन्तरं सकारादेशः लोपः अनन्तरम् अत्र समाहरण तत्परो अभूत् अत्र उत्वम् इति विसर्गस्य पञ्चविध आदेशः वयं दृष्टवन्तः अत्र अस्मिन् श्लोके एक वैशिष्ट्यमस्ति अस्तु वयम् अग्रे गच्छामः अन्वयः वयम् अनन्तरम् अत्र प्रथमम् एकवारं तस्य अर्थविषये पश्यामः अत्र कः विषयः इदानीं केवलं साम्राट् गच्छति किञ्चित् दूरपर्यन्तमेव सुदक्षिणा अनन्तरम् अन्य तस्य सेवकाः सर्वे आगताः दिलीपस्य सः किम् उक्तवान् भवन्तः सर्वे गच्छन्तु इतः परम् अहमेव एतस्याः सेवां करोमि नन्दिन्याः पश्यतु एकः साम्राट् अतः पदं साम्राट् पदं साम्राट् इत्युक्ते सामान्यराजा न महाराजः अन्यजनाः तस्य सेवां कुर्वन्ति अन्य केवलं जनाः न अन्य राजानः अपि एतस्य सेवां कुर्वन्ति तादृशः महाराजः इदानीम् एकः धेनोः सेवां करोति एकः विषयः अनन्तरम् अत्र एक व्रतं स्वीकृतवान् कः इदानीं धेनोः सेवा करणीया चेत् स्वयं तेन करणीयम् इति अत्र अस्ति वा न तस्य तो बहवः सेवकाः सन्ति एकैकं प्रेषयतु भवान् एतस्य स्नानं कारयतु चारणार्थं भवान् नयतु अनन्तरं जलपानं करोतु तस्य कण्डूयनं करोतु सर्वं कर्तुं शक्नोति किल सेवकाः सन्ति एव सः महाराजः किन्तु सः एकं व्रतं स्वीकृतवान् एतत् मम कार्यम् अहम् अन्यैः द्वारा एतत् न करोमि इति नन्दिन्याः सेवा व्रतरूपेण दिलीपः आचरितवान् अतः एव इदानीं यदा वनं प्रति गच्छामः तत्र महिला आगच्छति चेत् सम्यक् न भवति पत्नीं प्रेषितवान् किञ्चित् दूरं भवती आगतवती पर्याप्तम् इतः परम् अहं पश्यामि इति उक्त्वा सुदक्षिणां सः प्रेषितवान् अनन्तरम् अन्य सेवकान् अपि प्रेषितवान् इतः परं नन्दिन्याः सेवाम् अहमेव करोमि इति अतः सः नन्दिन्याः सेवां करोति कथं करोति इदानीं कीदृशः सीन् नन्दिनी गच्छति कुत्र गच्छति वनं प्रति गच्छति यदा सा वनं प्रति गच्छन्ती अस्ति तदा सम्राट् दिलीपः तस्याः सेवां करोति समाराधना आराधना इत्युक्ते सेवा आराधनं करोति तदपि सुष्ठु सम्यक् आराधनं करोति कथम् आराधनं करोति इत्युक्ते अत्र तस्य आस्वादवद्भिः कमलैः तृणानां कवलैः सः ददाति तस्य कृते कस्याः कृते नन्दिन्याः कृते तृणानाम् एक सामान्य तृणानां न आस्वादवद्भिः रुचिकर चयनं कृत्वा तादृश उत्तम तृणानाम् एक कवलम् इत्युक्ते एक मौत्फुल् कवलैः आराधनं करोति सेवां करोति अनन्तरं कण्डूयनैः सेवां करोति यदा धेनुः भवति तस्य कण्डूयनं कर्जनम् इति वदामः अथवा इच्छिङ्ग् यदा धेनुः भवति चेत् तस्य उपरि हस्तं प्रसार्य वयं कुर्मः किल चोरिञ्जु वर्तते तमिळ् भाषायां वदामः तद् धेनुः बहु इच्छति अतः तदपि सः करोति अनन्तरं दंशनिवारणैः यदा इदानीं वने गच्छति धेनुः अत्र वनमक्षिकाः सन्ति सामान्यतया वनमक्षिकाः पशूनां पीडनं करोति किल अतः वनमक्षिकाः आगत्य नन्दिन्याः शरीरे उपविशन्ति सर्वं सः निवारयति अनन्तरं सर्वं सेवा कथं सेवां करोति तस्याः कृते तृणानां कवलम् आस्वादवद्भिः बहु रुचिकर तृणानां कवलं ददाति अनन्तरं तस्य नन्दिन्याः शरीरे कण्डूयनं करोति अनन्तरं तस्याः उपरि मक्षिकाः वनमक्षिकाः आगच्छन्ति तान् निवारयति अनन्तरं
तस्याः अव्याहतैः स्वैरगतैः सः गच्छति। कथम् इत्युक्ते इदानीम् एषः दिलीपः नन्दिनीं नयति वा न। यदा सामान्यतया अस्माकं सेवकाः किं कुर्वन्ति, नन्दिन्याः अथवा धेनोः कण्डे किमपि एक रज्जुं स्थापयति अनन्तरं नयति, तादृशं न। इदानीं नन्दिनी स्वैरगतैः सा तस्याः इच्छानुसारं सा गच्छति, अनन्तरम् अव्याहतैः ईदृशं न गच्छतु अत्र गच्छतु इति तदपि दिलीपः न करोति। अत्र यदा ईदृशं किमपि एकं मार्गं सा स्वीकरोति चेत् सः एतत् मार्गः एषः मार्गः उत्तमः न, ईदृशं करोतु इति सः न किमपि विरोधं न करोति। नन्दिन्याः इच्छानुसारं सा यत्र गन्तुम् इच्छति तत्र एषः अपि गच्छति, सेवां करोति इति। अनन्तरं सः समाराधन तत्परः अभूत्। तत्परः इत्युक्ते तदेव मम कार्यं, तदेव तस्य आसक्तिः, अन्य किमपि कार्यं नास्ति। इदानीं नन्दिन्याः सेवा एव मम कार्यं। तत्परः तत्र एव तस्य आसक्तिः इति अर्थे तत्परः अभूत् आसीत् इति अर्थः। अत्र अवगमनम् अभवत् वा? अत्र किमपि सन्देहः अस्ति चेत् कण्डूयनं तर्जनम् इति वदामः, स्क्राचिङ्ग् सर्वं कण्डूयनं। दंश इत्युक्ते वनमक्षिका निवारणम्। आस्वादन टेस्टी रसवत् आस्वादवद्भिः कवलैः, कवल इत्युक्ते एक मौत्फुल् तृणानाम्। अनन्तरम् अव्याहत, व्याहत इत्युक्ते विरोधं करोति, निरुद्धं, स्टाप् इति वदति किल, तद् व्याहत। इति अव्याहत, नो स्टाप्, अव्याहत। अनन्तरं स्वैरगतैः तस्याः इच्छानुसारं सा गच्छति। अनन्तरं तस्याः नन्दिन्याः साम्राट् महाराजः समाराधन इत्युक्ते सेवा, समाराधने तत्परः, तदेव मम कार्यम् इति सः आसीत्, अभूत्। लुङ् भूतकालात् अर्थे अस्ति। अस्तु, अत्र किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु, नो चेत् वयम् अत्र तात्पर्यं पुस्तके दत्तमस्ति, यत् मया उक्तं तद् अत्र दत्तमस्ति, एकवारं पठामि, भवन्तः शृण्वन्तु, अनन्तरम् अत्र किमपि सन्देहः अस्ति चेत् पृच्छतु। सुदक्षिणा आश्रमं प्रति निवृत्ता, सेवकाः अपि प्रत्यागच्छन्। राजा दिलीपः एकाकी धेनुं नयन् अरण्यमार्गे गतवान्। सः धेनवे तृणानि खादितुं ददाति स्म। तानि तृणानि बहु रुचिकराणि आसन्। तदा तदा राजा धेनोः शरीरस्य उपरि हस्तं प्रसार्य कण्डूयनं करोति स्म। शरीरे स्थितान् दंशान् दूरीकरोति स्म। नन्दिनी यत्र गन्तुम् इच्छति तत्रैव राजा अपि गच्छति स्म। तस्याः गमनस्य निषेधं न करोति स्म। एवं विविध प्रकारैः चक्रवर्ती दिलीपः तां नन्दिनीं सेवितवान्। इतः परम् अन्वयक्रमः। अत्र अन्वयक्रमः भवति चेत् किं करणीयम्? अत्र क्रियापदं कुत्र अस्ति इति अन्वेषः करणीयः। अत्र क्रियापदम् अस्ति अभूत्। अभूत् एक लुङ्, भूतकालः एव अभूत्। अभूत् इत्युक्ते आसीत् इति भवति। अभूत् अभवत्। कः अभूत्? सः, सः इति पदम् अस्ति। सः अभूत्। कीदृशः सः? सम्राट्। सः सम्राट् अभवत्। कीदृशः अभूत्? समाराधन तत्परः अभूत्। सः सम्राट् समाराधन तत्परः अभूत्। कस्याः समाराधन तत्परः? तस्याः सम्राट्, सः सम्राट् तस्याः समाराधन तत्परः अभूत्। कैः समाराधनम्?
कथं सः समाराधनं कृतवान् अत्र कैः समाराधनं कवलैः पुनः कीदृशैः कवलैः आस्वादवद्भिः कवलैः रुचिकरकवलैः केषां कवलैः तृणानां कवलैः पुनः कैः कण्डूयनैः पुनः कैः सेवां कृतवान् पुनः कण्डूयनैः सेवां कृतवान् पुनः कैः दंशनिवारणैः पुनः कैः स्वैरगतैः कीदृशैः स्वैरगतैः अव्यागतैः स्वैरगतैः सः सम्राट् आस्वादवद्भिः तृणानां कवलैः कण्डूयनैः दंशनिवारणैः अव्यगतैः स्वैरगतैः च तस्याः समाराधनतत्परः अभूत् इति इदानीं वयम् अन्वयं प्राप्तवन्तः। अत्र अन्यरीत्या अपि वयम् एतदपि भवतु किं कुर्मः यदा पदविच्छेदः कृतः तदा अत्र प्रथमाविभक्ति मध्ये कानि पदानि सन्ति द्वितीया मध्ये कानि सन्ति इति पृथक् कुर्मः चेत् तत्रापि अर्थ अवगमनं भवति अनन्तरम् अन्वयः सुलभतया मिलति। इदानीम् अत्र पश्यामः चेत् प्रथमाविभक्ति मध्ये पदानि कानि सः प्रथमाविभक्ति सम्राट् प्रथमाविभक्ति अन्य किमपि प्रथमाविभक्ति मध्ये अस्ति वा? समाराधनतत्परः प्रथमाविभक्ति अतः समाराधनतत्परः इति एक पदं प्रथमाविभक्ति मध्ये अस्ति सः इति एक पदं प्रथमाविभक्ति मध्ये अस्ति अनन्तरं सम्राट् एक पदं अत्र प्रथमाविभक्ति मध्ये अस्ति। द्वितीया विभक्ति मध्ये किमपि न दृश्यते। तृतीया बहूनि पदानि सन्ति आस्वादवद्भिः कवलैः कण्डूयनैः दंशनिवारणैः अव्याहतैः स्वैरगतैः इति बहूनि पदानि अत्र तृतीयाविभक्ति मध्ये सन्ति। अनन्तरं चतुर्थी नास्ति पञ्चमी नास्ति षष्ठी षष्ठी मध्ये तस्याः एक षष्ठीपदमस्ति तृणानाम् इति एक षष्ठीपदमस्ति ईदृशं पृथक् पृथक् अत्र वयं कागदे लिखामः। अनन्तरं सप्तमी अस्ति वा नास्ति अत्र क्रियापदम् अभूत् अस्ति। अतः इदानीम् ईदृशं वयं लिखामः चेत् अत्र सुलभं भवति। सः सम्राट् समाराधन तत्परः तत्र एव अन्वयः प्राप्तः सः सम्राट् समाराधन तत्परः। अनन्तरं सः अभूत् अभूतो आगच्छति एव क्रियापदम् अन्ते आगच्छति एव। अनन्तरं सः तृणानाम् आस्वादवद्भिः कवलैः कण्डूयनैः दंशनिवारणैः अव्यागतैः स्वैरगतैः च तस्याः समाराधनतत्परः अभूत् इति एतत् सर्वं यदा तृतीयविभक्ति मध्ये बहूनि पदानि सन्ति सर्वं कथम् एषः सेवां कृतवान् इति एकैकं दर्शयति। कण्डूयनैः दंशनिवारणैः अनन्तरं कवलैः कवलैः इत्युक्ते पुनः कीदृशकवलैः आस्वादवद्भिः कवलैः आस्वादवद्भिः कीदृशकवलैः तृणानां कवलैः कवल इत्युक्ते मौत्फुल् एक स्माल् पोर्शन् आफ् एतद् तृणानां कवलैः। तदपि एक मार्गः कथञ्चित् अस्माभिः किं करणीयम् एक अन्वयः वाक्यरीत्या पदानां क्रमेण स्थापनीयम्। अस्तु इदानीं किं भवति पार्सिङ्ग् पदविश्लेषणम् आरम्भे किं पदम् अस्ति आस्वादवद्भिः अतः तका आस्वादवत् तकारान्तः पुल्लिङ्गः आस्वादिशब्दः तृतीया बहुवचनम् आस्वादवत् इति मतु प्रत्ययः रेणुमत् तादृशं लिखामः किल। अतः एतत् आस्वादवत् एतत् तद्धितं मतु प्रत्ययः अत्र अस्ति तद्धितपदम्। अनन्तरं कवलैः अकारान्तः पुल्लिङ्गः कवलशब्दः तृतीया बहुवचनम्। अनन्तरं तृणानां
तृणं नपुंसकलिङ्गपदम्। अतः नपुंसकलिङ्ग तृण शब्दः षष्ठी बहुवचनम्। अनन्तरं कण्डूयनैः कण्डूयनं तदपि नपुंसकलिङ्ग। अकारान्तः नपुंसकलिङ्ग कण्डूयन शब्दः तृतीय बहुवचनम्। अनन्तरं दंश निवारणैः पुनः दंश निवारणम्। अतः अकारान्तः नपुंसकलिङ्ग दंश निवारण शब्दः तृतीय बहुवचनम्। च एक अव्ययम्। अनन्तरम् अव्याहतैः तदपि अव्याहतम्। अतः नपुंसकलिङ्गम्। अकारान्तः नपुंसकलिङ्गः अव्याहत शब्दः तृतीय बहुवचनम्। अनन्तरं स्वैरगतैः स्वैरगतम्। अतः पुनः तद् नपुंसकलिङ्गः। अकारान्तः नपुंसकलिङ्गः स्वैरगत शब्दः तृतीय बहुवचनम्। अनन्तरं सः दकारान्तः तद् शब्दः पुल्लिङ्गः प्रथमा विभक्ति एकवचनम्। तस्याः दकारान्तः तद् शब्दः स्त्रीलिङ्गः षष्ठी एकवचनम्। सम्राट् अत्र सम्राट् जकारान्तः जकारान्तः सम्राज् शब्दः पुल्लिङ्गः प्रथमा विभक्ति एकवचनम्। केन कारणेन सम्राज् प्रातिपदिकं सम्राट् भवति इत्युक्ते सम्राज् केचन पदानि पदसंज्ञां प्राप्नुवन्ति किल पदं तद् जकारान्तः भवितुं न अर्हति। अतः परिवर्तनं भवति। राजा इत्युक्ते जकारान्तः न आकारान्तः। राजन् अत्र जकारान्तः नकारान्तः किन्तु केवलम् अत्र जकारान्त पदं न भवति। अतः तस्य परिवर्तनं करणीयम्। अतः अत्र टकारः भवति सम्राट् इति। किन्तु जकारान्त प्रातिपदिकं सम्राज् एव प्रातिपदिकं पुल्लिङ्ग प्रातिपदिकम्। अनन्तरं समाराधन तत्परः अकारान्तः पुल्लिङ्ग समाराधन तत्पर शब्दः प्रथमा विभक्ति एकवचनम्। अनन्तरम् अभूत् अभूत् एक भूतकालः लुङ् इति लकारः। लुङ् लकारे प्रथमपुरुष एकवचनम् अभूत् भूधातोः भूधातुः परस्मैपदी धातु भूधातोः अभूत् लुङ्। अत्र भूतकाले लकारत्रयम् अस्ति। एकः तो लुङ् लुङ् अधिक प्रयोगः न भवति काव्येषु भवति। अनन्तरं लङ् वयं सामान्यतया लङ् एव उपयोगं कुर्मः अपठत् अलिखत् सर्वं लङ्। अनन्तरं लिट् लिट् परोक्षभूतकालः तद् अत्र जगाम पाठ तादृशं भवति। अनन्तरं चालयामास दर्शयामास सर्वं लिट्। अत्र काव्येषु लङ् अधिकं न दृश्यते। काव्येषु अधिकं लिट् अनन्तरं लुङ्। वाल्मीकिः लिट् प्रियः। बहु अधिक लिट् प्रयोगं वयं वाल्मीकि रामायणे द्रष्टुं शक्नुमः श्लोकेषु। अनन्तरं लुङ् अपि भवति बहु अत्यन्तं विरलतया लङ् भवति। किन्तु वयं किं कुर्मः वयं लिट् न जानीमः लुङ् न जानीमः केवलं लङ् जानीमः। कारणं एतद् लङ् रूपम् अत्र लट् रूपेण गच्छति। अधिक कष्टं न भवति। आरम्भे अकारः भवति अनन्तरं यथा
गच्छति अगच्छत् पठति अपठत् धातु रूपं समानं गच्छति अधिक परिवर्तनं न भवति आरम्भे अकारः अनन्तरं ति स्थाने यत् भवति अपठत् पठति अपठत् अलिखति अलिखत् बहु सुलभं भवति अतः तद् वयं तु यत् सुलभमार्गः अस्ति तदेव वयं स्वीकुर्मः किल अतः अत्र लङ् प्रयोगः अस्माकम् आधुनिक सम्भाषणे अत्र लुङ् अपि आरम्भे प्रथम आ एव भवति किन्तु तद् अधिक प्रयोगः नास्ति कारणं यदा लट् इव अथवा न गच्छति किञ्चित् अधिकभेदः भवति प्रथमपुरुषे एव सुलभं भवति तृच् प्रत्यय एव भवति पठिता पठितारौ पठितारः तद् लुङ् पठिता पुनः तृच् पट् तृच् भवति पठिता एव भवति गन्ता गन्तारौ गन्तारः गम् धातोः तृच् भवतु तत्र भेदाः बहवः भवन्ति अनन्तरं रूपाणि भिन्नानि भवन्ति इति कारणात् लुङ् वयं सम्भाषणे वा लेखने वा उपयोगं न कुर्मः अनन्तरं लिट् अपि वयं न पठितवन्तः कष्टमस्ति इति कारणात् तत्र डब्लिङ्ग् भवति बभूव सर्वं डब्लिङ्ग् द्वित्वं भवति तदपि कष्टम् अतः लङ् सुलभम् इति कारणात् अस्माकं परिचित एकः भूतकालः लङ् किन्तु अस्माभिः ज्ञातव्यम् अत्र यदा वयं काव्यं पठामः अत्र लुङ् पदं वयं पश्यामः अनन्तरं लिट् पदं वयं पश्यामः अतः एतत् सर्वम् उक्तवान् अस्तु इदानीं अग्रे किं कुर्मः यदपि अभवत् पार्सिङ्ग् विश्लेषणमपि वयं कृतवन्तः अग्रे समसनम् अत्र समासविषये पश्यामः दंशनिवारणैः दंशानां निवारणानि षष्ठी तत्पुरुषः दंशनिवारणानि तैः कारणम् अत्र पदं दंशनिवारणैः इति श्लोके अस्ति अतः तद् आनेतव्यं तृतीया बहुवचनम् अतः अत्र कमा कृत्वा तैः कुर्मः चेत् दंशनिवारणैः किमर्थम् अत्र कालिदासः एतद् बहुवचनप्रयोगं कृतवान् इत्युक्ते दिलीपः एकवारम् एव दंशनिवारणं कृतवान् इत्युक्ते न बहुवारं यदा यदा एकः दंशः आगच्छति मक्षिका आगच्छति तस्य निवारणं कृतवान् पुनः एकवारमेव तृणानां कबलं दत्तवान् वा न पुनः पुनः दत्तवान् अनन्तरं कण्डूयनम् एकवारमेव कृतवान् वा न पुनः पुनः कण्डूयनं कृतवान् इति बोधयितुं वर्णयितुं कालिदासः रचितवान् अस्ति अनन्तरम् अव्यागतैः स्वैरगतैः सः सर्वदा तस्य पृष्ठभागे गच्छन् आसीत् सेवा कीदृशं कृतवान् सामान्यतया अत्र सेवकस्य कृते वयं दद्मः चेत् सेवकः किं करोति यदा सः श्रान्तः भवति सः किं करोति तस्य बन्धनं करोति धेनोः यत्र कुत्रापि वृक्षस्य समीपे अनन्तरं सः निद्रां करोति अनन्तरं जलपानार्थं सः गच्छति अनन्तरम् आगत्य नयति तादृशं न कृतवान् सर्वं चित्रम् अस्माकं पुरतः आगन्तव्यः तदेव अत्र विषयः आस्वादनविषयः अस्तु अनन्तरम् अत्र दंशनिवारणैः दृष्टवन्तः बहु सुलभं षष्ठी तत्पुरुषः अनन्तरम् अव्यागतैः अत्र एकः नञ् तत्पुरुषः न व्याहतानि अव्याहतानि व्याहत इत्युक्ते ब्लाकेज् रोदनं रुद्धः तत्सर्वं न व्याहत इत्युक्ते फ्रीडम् अव्याहतानि अव्याहतैः कारणम् अत्र सुप् कारणात् अत्र तृतीयविभक्तिसूचनार्थं कमा कृत्वा न व्याहतानि अव्याहतानि अव्याहतानि कमातैः अव्याहतैः स्वैरगतैः स्व इच्छया इति अर्थः स्वैराणि गतानि स्वैरगतानि कर्मधारयः अनन्तरं स्वैरगतानि तैः तद् केवलं सुप् निमित्तं तत्र तृतीयविभक्ति बहुवचनं तत् कथं वयं सूचयामः स्वैरगतानि इति पदं प्राप्तं समस्तपदं प्राप्तं किन्तु तृतीयविभक्ति बहुवचनं कथं वयं सूचनीयम् एकः मार्गः दर्शितवन्तः अस्माकं वैयाकरणाः
क्षमा कृत्वा तैः इति लिखतु इति। अतः तद् वयम् आचरामः। अस्तु, समाराधनतत्परः, तत्परः तत्तेव परः यस्य सः तत्परः इति बहुव्रीहि, किन्तु सामान्यतया तत्परः बहुपरिचितपदम् इति कारणात् स्वयम् अर्थं बोधयति इति अपि एकः विषयः अस्ति। अतः तत्परः बहुव्रीहि पदम् इति स्वीकरोति चेत् तत्येव परः यस्य सः तत्परः, अथवा तत्परः इति एकं पदं तादृश एकं परिवर्तनं जातम्। इदानीं तत्परः एकं पदम् इति एव वयं स्वीकर्तुं शक्नुमः। तत्र एव आसक्तिः इति अर्थे, तदेव प्रधानकार्यम् इति अर्थे तत्परः। अनन्तरं समाराधनतत्परः, अत्र तत्परः वयं दृष्टवन्तः। अनन्तरं समाराधने तत्परः, आराधने तत्परः, सम्यक् आराधने, समाराधने तत्परः, समाराधनतत्परः। अत्र समाराधने इति सप्तमी अस्ति इति कारणात् सप्तमी तत्पुरुषः। अत्र किमपि अलङ्कारः नास्ति, अस्मिन् श्लोके अलङ्कारः नास्ति। अनन्तरं छन्दः, अत्र इन्द्रवज्रावृत्तं। कथम् इन्द्रवज्रावृत्तम् इति पश्यामः चेत् आरम्भे आ गुरु, अनन्तरं कण्डूयने, यद्यपि का परे एक संयुक्ताक्षरम् अस्ति इति कारणात् तदपि गुरु। अनन्तरम् अव्याहतैः, अत्र आ अस्ति किन्तु परे एक संयुक्ताक्षरम् इति कारणात् गुरु। अनन्तरं सम्राट् सा, किन्तु परे एक संयुक्ताक्षरम् अस्ति इति कारणात् गुरु। अतः आरम्भाक्षरं सर्वत्र गुरु अस्ति इति कारणात् सर्वत्र इन्द्रवज्रावृत्तम्। केवलं गुरु अस्ति इति कारणात् इति न, अन्य पदानि अपि यदा इन्द्रवज्रा मध्ये भवति तादृशम् अस्ति, 11 भवति, एकैक पादे सर्वम् अस्ति। किन्तु वयं जानीमः यदा ईदृशं एक दीर्घ किमपि पादः भवति चेत् एकवारं पश्यामः चेत् तद् वयम् अवगच्छामः। पुनः सामान्यतया कविः किं करोति इत्युक्ते एक सर्गं स्वीकरोति चेत् तेषां सामान्यतया वयं द्रष्टुं शक्नुमः काव्येषु एकमेव छन्दः स्वीकृत्य लिखति। अनन्तरम् अग्रिमसर्गे छन्दपरिवर्तनं भवति। अनन्तरम् अन्य एकः विषयः, सामान्यतया अन्तिमश्लोकः भिन्नछन्दे भवति। तत् सर्वम् एक स्टैल् अथवा आचरन्ति तादृशं। पूर्णतया एकछन्दमध्ये न भवति, केवलम् अन्तिमश्लोके एकछन्दपरिवर्तनं कुर्वन्ति। अनन्तरं द्वितीयसर्गे अथवा अध्याये किमपि नूतनछन्दं स्वीकर्तुं शक्नुवन्ति, अथवा पूर्वतनछन्दः अपि भवति। अनन्तरं मध्ये पूर्णतया पूर्णग्रन्थे एकछन्दः कदापि न भवति। मध्ये इवन् वयं स्वीकुर्मः चेत् भगवद्गीता मध्येपि छन्दपरिवर्तनं भवति एव, तद् आवश्यकमेव। अस्तु, इदानीं किमपि सन्देहः अस्ति वा? अत्र किमपि सन्देहः अस्ति चेत् पृच्छतु, नो चेत् समयः गतः। इदानीम् अहं बहिः आगच्छामि। कथं भवन्तः अवगतवन्तः वा? कालिदासस्य रघुवंशश्लोकः वयम् एकवारं पठामः चेत् अर्थ अवगमनं न भवति। कारणं वृत्तं बृहत् वृत्तमस्ति, अतः किञ्चित् जागरूकतया सन्धिविच्छेदं कृत्वा पठनीयम्। अनन्तरम् एकवारम् अर्थ अवगमनं भवति, तदनन्तरं वयं तस्य फ्यान्स् भवामः कालिदासस्य। अस्तु, किमपि सन्देहः अस्ति चेत् कृपया रसिकाः भवामः। सन्देहः अस्ति चेत् कृपया पृच्छतु, नो चेत् वयं शान्तिमन्त्रेण समापयामः। अस्तु, किमपि सन्देहः नास्ति चेत् वयं समापयामः। सन्देहः अस्ति वा? कृपया शान्तिमन्त्रं वदति वा? सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। श्री गुरुभ्यो नमः। हरिः ॐ।